पंचमुखी हनुमान जी का ये गुप्त धन मंत्र आपने एक बार भी सुन लिया तो आपके जीवन में ऐसी धन वर्षा शुरू होगी कि घर बैठे पैसा ही पैसा आने लगेगा। क्योंकि यह कोई साधारण मंत्र नहीं है भक्तों, यह भगवान हनुमान के पंचमुखी स्वरूप का वह रहस्यमयी मंत्र है जिसकी शक्ति से भाग्य के ताले अपने आप खुलते हैं और दुर्भाग्य भी सौभाग्य में बदल जाता है। क्योंकि रत्नमालाओं से सुशोभित सिंह वक्त्रधारी पंचमुख वीर हनुमान जी जब इस मंत्र के माध्यम से प्रसन्न होते हैं तो कई कोटियों की संपदा एकत्र होकर आपके जीवन में प्रवेश करती है। यह मंत्र लक्ष्मी को आकर्षित करने वाली वह मंत्र शक्ति है जो उन भक्तों तक सीधी पहुंच बनाती है जिनके हृदय में श्रद्धा और विश्वास होता है। अगर आपके पास काम है पर पैसा नहीं है, मेहनत है पर फल नहीं मिल पाता है, तो यह मंत्र उस रुकावट को तोड़ने की दिव्य चाबी है भक्तों। बस आप सच्चे मन से पंचमुखी हनुमान जी का ध्यान करते हुए इस मंत्र उच्चारण पाठ को संख्या के अनुसार पूरा 108 बार सुनिए और फिर देखिए हनुमान जी कैसे आपके घर में सुख समृद्धि और लक्ष्मी का वास कराते हैं। सच्चे मन से पूरा श्रवण करें और अपना जीवन आप भी खुशहाल बनाएं भक्तों। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पंचास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पंचमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पंचास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पंचमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पंचास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पंचमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पंचास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पंचमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पंचास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पंचमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पंचास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पंचमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पंचास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पंचमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पंचास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पंचमुखाय लक्ष्मीवर्धाय स्वाहा।
रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा।
रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा।
रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा।
रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा।
रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा।
रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा।
रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा।
रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा।
रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभो एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा।
रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा। रत्नमाला विभूषो यो रक्तवर्णो महाबलः सिंहवक्त्रधरो वीरः कोटिधनप्रदः प्रभु एकवक्त्रः पञ्चास्यः कालाग्निसदृशप्रभः जपमात्रेण तस्यैव सम्पदां निर्झरो भवेत्। ॐ ह्रीं ऐं हं हनुमते पञ्चमुखाय लक्ष्मीवर्धाय स्वाहा।
अगर आप चाहते हैं कि ये चमत्कार आपके जीवन में हमेशा बनी रहे तो आप सही कर्म करते रहें और इस मंत्र पाठ को कम से कम 11, 21 या 108 दिन तक लगातार पूरा सुने। मंत्र को लाइक करें, जय हनुमान कमेंट में लिखें और चैनल को सब्सक्राइब कर दरबार की घंटी जरूर बजाएं। धैर्य रखें, हनुमान जी आपको हमेशा खुश रखेंगे भक्तों।